ओंकारो बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुदरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् वृषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराणं सप्तमस्कंध पंचदश अध्याय। गृहस्थंक निमंते मुख्य धर्मर वर्णना। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुरसिका भुवि भावुकाः। नारद उवाच कर्मनिष्ठा द्विजाः केचित् तपोनिष्ठा नृपाः परे स्वाध्यायन्ये प्रवचने ये केचित् ज्ञानयोगयोः। ज्ञाननिष्ठाय देयानि काव्यानान्यत्वम् इच्छिता देवै च तदभावे स्यात् इतरेभ्यो यथार्हता। द्वौ दैवे पितृकार्ये त्रीणैकैकम् उभयत्र वा भोजयेत् सत्सुमृद्धोऽपि श्राद्धे कुर्यान् विस्तरम्। देशकालोचित श्रद्धा द्रव्यपात्रार्हणानि च सम्यक् भवन्ति नैतानि विस्तरात् स्वजनार्पणात्। देशे काले च सम्प्राप्ते मुन्यन्नं हरिदैवतं श्रद्धया विधिवत पात्रे न्यस्तं कामधुगक्षयम्। देवर्षि पितृभूतेभ्य आत्मने सुजनाय च अन्नां संविभजन् पश्येत् सर्वं तत्पुरुषात्मकम्। न नद्यादामिषं श्राद्धे न चाद्यात् धर्मतत्त्ववित् मुन्यन्यैः स्यात् परः प्रीतिर्यथा न पशुहिंसया। नैतादृशः परो धर्मो नूनं सद्धर्मं वीक्षितां न्यासो दण्डस्य भूतेषु मनोवाक्याय जरस्रजः। एके कर्ममयान् यज्ञान् ज्ञानिनो यज्ञवित्तमः
आत्मसंयममनोनिह जुहति ज्ञानदीपिते द्रव्यजज्ञैर्जक्ष्यमाणं दृष्ट्वा भूतानि बिभ्यति येषम् अकरुणो हन्यात् तज्जज्ञो यशत्रुध्रुवम् तस्मात् दैवोपन्नैव मुन्यो नैपानेनापि धर्मवित् सन्तुष्टो अहरः कुर्यात् नित्यनैमित्तिकक्रिया विधर्मः परधर्मश्च आभास उपमाचलः अधर्म शाखा पंचमो धर्मज्ञो धर्मवत् त्यजेत् धर्मबाधो विधर्मः स्यात् परधर्मो न्यचोदितः उपधर्मस्तुपाखण्डो दम्भो वा शब्दवित्सलः जस्तिच्छया कृतः कुम्भीर आभासो याश्रमात् पृथक् स्वभावो विहितो धर्मः कश्चनिष्ठः प्रशान्तये धर्मार्थम् अपि नेहेत जात्रार्थं बाधनो धनम् अनिहानिहमानस्य महाहेरीव वृत्तिदा सन्तुष्टस्य निरीहस्य स्वात्मारामस्य तत्सुखम् कुतस्तत् कामलोभेन धावतो अर्थे हयाश्रिशः सदा सन्तुष्टमनसः सर्वाः सुखमया दिशः शर्कराकण्टकादिभ्यो जतोपानत्पदः शिवम् सन्तुष्टः केन वा राजन् न वर्तेतापि वारिणा कोपश्च जयैकार्पण्यात् गृहपालायते जनः असन्तुष्टस्य विप्रस्य तेजो विद्या तपोजसः स्रवन्ति इलोकुइल्लेन ज्ञानं चैवावकीर्यते कामशान्तं चक्षुर्भ्यां क्रोधस्य हि तत्फलोदयात् तनुजाति जनोजाति न लोभस्य जित्वा भुक्त्वा दिशो भुवः पंडिता बहवो राजन् बहुज्ञाः संशयच्छिदः सदसत्पतयोप्येके असन्तोषात् पतन्त्यधः असङ्कल्पा जयत्कामं क्रोधं काम विवर्जनात् अर्थान् अर्थेक्षया लोभं भयं तत्त्वावमर्शनात् अन्वीक्षिक्या सुखमोहौ दम्भं महत् उपासया योगान्तरयान्मौनेन हिंसां कायादनिहया कृपया भूतजं दुःखं दैवं जह्यात् समाधिना आत्मजं योगवीर्येण निद्रां सत्त्वनिसेवया रजस्तमस्तसत्त्वेन सत्त्वं चोपशमेन च एतत् सर्वं गुरौ भक्त्या पुरुषो ह्यञ्जसा जयेत् यस्य साक्षात् भगवती ज्ञानदीपप्रदे गुरौ मर्त्या श्रद्धा श्रुतं तस्य सर्वं कुञ्जरशौचवत् एष वै भगवान् साक्षात् प्रधानः पुरुषेश्वरः योगस्वरैर्विमृग्याग्निं लोकजं मन्यते नरम् षड्वर्गः संयमैकान्तः सर्वानियमचोदनः तदन्ता जदिनो योगा नाबाहेयुः श्रमावः यथा वार्तादयो ह्यर्था योगस्यार्थं न बिभ्रति अनर्थाय भवेजुस्ते पूर्तं इष्टं तथा सतः यश्चित्तविजये जत्तः स्यानिःसङ्गो परिग्रह एको विविक्तशरणो भिक्षुर्भिक्षामितासनः देशे शुचौ समे राजन् संस्थाप्यम् आसन्नामात्मनः स्थिरं समं सुखं तस्मिन् आसितजङ्गभूमिति प्राणापानौ सन्निरुन्ध्यात् पुरकुम्भकरे चकैः यावन् मनस्त्यजेत्कामान् सोनासाग्रनिरीक्षणः जतो जतो निस्सरति मनः कामहतं भ्रमत् ततस्तत उपाहृत्य हृदि रुन्द्याच्छनेर्बुधः एवम् अभ्यसत चित्तं कालेनायसा जते अनिशं तस्य निर्वाणं जात्यनिन्दनवैनगत् कामादिभिर्नवाभिद्धं
प्रशान्ताखिलवृत्तिजत् चित्तं ब्रह्मसुखसृष्टं नैवोत्तिष्ठेते कर्हिते यः प्रव्रज्य गृहात् पूर्वं त्रिवर्गा भवनात् पुनः यदि सेवेत तान् भिक्षु स वैवन्ता सपत्रपः जै स्वदेहस्नुतो नात्मा मर्त्यो विकृमिव श्मशात् त एनाम् आत्मसात् कृत्वा श्लाघयन्ति सत्तमः गृहस्थस्य क्रियात्यागो व्रतत्यागो बटोरपि तपस्विनो ग्रामसेवा भिक्षुरिन्द्रियलोलता आश्रमापासदाहेते खलाश्रम विडम्बका देवमाया विभुरां स्वान् तपेशेतानुकम्पया आत्मानं चेदपि जानीयात् परं ज्ञानधुताशयः किमिच्छन् कस्य वा हेतुर्देहं पुष्णाति लम्पटः आहुः शरीरं रथम् इन्द्रियाणि हयान्भिषून्मन इन्द्रियेशं वर्त्मनि मात्राधिषणां च श्रुतं सत्त्वं बृहत् बन्धुरिमि ससृष्टम् अक्षं दशप्राणमधर्मधर्मौ चक्रेऽभिमानं रथिनं च जीवं धनुर्हितस्य प्रणवं पठन्ति शरं तु जीवं परमेव लक्ष्यम् रागो द्वेषश्च लोभश्च शोकमोहो भयं मदः मानो अवमानोऽसूया च माया हिंसा च मत्सरः रजः प्रमादः क्षुन्निद्रा सत्रवस्तेव मादयः रजस्तमः प्रकृतयः सत्त्वप्रकृतयः क्वचेत् यावत् नृकाय रथमात्मवशोपकल्पं दत्ते गरिष्ठचरणार्चनया निशातं ज्ञानासीमच्युतबलो दधस्तशत्रुः स्वराज्यतुष्टोपशान्त इदं विजयात् नो चेत् प्रमत्तसहित्र्यवादिसूता नित्योत्पथं विशदयस्यु निक्षिपन्ति तेदश्च सहयुतसुतममुन्तमुन्धे संसारकपौर्मृत्यु भये क्षिपन्ति प्रवृत्तं च निवृत्तं च द्विविधं कर्म वैदिकम् आवर्तेत प्रकृतेन निवृत्तेन श्रुतेमृतम् हिंस्रं द्रव्यमयं काम्यम् अग्निहोत्राद्यशान्तिदं दर्शश्च पूर्णमासश्च चातुर्मास्यं पशुश्रुतः एतदिष्टं प्रवृत्ताख्यं भूतं प्रभूत एव च पूर्तं सुराळया राम कूपाजीव्याधिलक्षणम् द्रव्यसूक्ष्मविपाकश्च धूमो रात्रिरपक्षयो अयनं दक्षिणं सोम दर्श औषधिविरुधः अन्नं रेत इति ज्ञेश पितृजानं पुनर्भवः एकैकस्येनुना पूर्वं भूत्वा भूत्वेह जायते निषेकादि श्मशानान्तैः संस्कारैः संस्कृतो द्विजः इन्द्रियेषु क्रियाजज्ञान् ज्ञानदीपेषु जुहति इन्द्रियाणि मनस्सुम्य वाचि वैकारिकं मनः वाचं वर्णसमाम्नाये तमोङ्कारेश्वरे न्यसेत् ओङ्कारं बिन्दुनादेतं तं तु प्राणे महत्युमम् अग्निः सूर्यो दिवा प्राह्नः शुक्लो राकोत्तरं स्वराट् विशश्च तैजसः प्राज्ञः चतुर्वात्मा समन्वयात् देवजानम् इदं प्राहुर्भूत्वा भूत्वानुपूर्वशः आत्मयाज्युपशान्तात्मा ह्यात्मस्थो न निवर्तते जयते पितृदेवानां यने वेदनिर्मिते शास्त्रेण चक्षुषा वेद जनस्तोऽपि न मुह्यति आदावन्ते जनानां सत् बहिरन्तः परावरं ज्ञानं ज्ञेयं वचो वाच्यं तमो ज्योतिस्त्वयं स्वयम् अबाधितोऽप्यहाभ्यासो यथा वस्तु तया श्रुत दुर्घटत्वादैन्द्रियकं तद्वतर्थविकल्पितम्
इत्यादीनां यथार्थानां छाया न कथमापि न संघातो विकारोऽपि न पृथग्नान्वितो मृषा धातवो अवयवित्वाच्च तन्मात्रा वयवैर्विना न सूर्य सत्यवयवीन्यसन्नवयोऽन्ततः साक्षात्तृस्य भ्रमास्तावत् विकल्पे सति वस्तुनः जाग्रत् स्वापौ यथा स्वप्ने तथा विधि निषेधता भावाद्वैतं क्रियाद्वैतं द्रव्याद्वैतं तथात्मनः वर्तयन् स्वानुभूतेः त्रीन् स्वप्नान् धुनुते मुनिः कार्यकारणवस्तैक्यम् अर्शनं पटतन्तुवत् अवस्तुत्वात् विकल्पस्य भावाद्वैतं तदुच्यते यद्ब्रह्मणि परे साक्षात् सर्वकर्म समर्पणं मनोभक्तानुभिः पार्थ क्रियाद्वैतं तदुच्यते आत्मजाया सुतादीनाम् अन्येषां सर्वदेहिनां यत्सर्थ कामयोरैक्यं द्रव्याद्वैतं तदुच्यते यज्जस्य वा निषिद्धं स्यात् येन तत्र जतो नृपौ सोतेने हेतकर्माणि नरो नान्यैरनापदी एतैरन्यश्च वेदोक्तैर्वर्तमानः स्वकर्मभिः गृहे पश्य गतिं जायात् राजंस भक्तिकां नरः यथा हि चूयं नृपदेवदुश्चदात् आपद्गुणादुत्तरतात्मनः प्रभो यत्पादपङ्केरुहसेवया भवा न हर्षजिन्नत् जिद्दिग्गजक्रतून् अहं पुरा भवं कश्चित् गन्धर्व उपबर्हणः नाम्नातीते महाकल्पे गन्धर्वाणां सुसम्मतः रूपं रूपोपेशल माधुर्य सौगन्ध्या प्रियदर्शनः स्त्रीणां प्रियतमो नित्यं मत्तस्तु गुरुलम्पटः एकदा देवसत्रे तु गन्धर्वाप्सरयां गणः उपहूता विश्वश्रुभिः हरिगाथोपगायने अहं च गायन्स्तद्विद्वान् स्त्रीभिः परिवृतो गतः ज्ञात्वा विश्वश्रुतिस्तन्मे हेळनं से पुरोजसा जाहि त्वं श्रुततामासु नस्तश्री कृतहेळनः तावत्स्यामहं यज्ञे तत्रापि ब्रह्मवादिनां शुश्रूयानुषङ्गेण प्राप्तोऽहं ब्रह्मपुत्रतां धर्मस्ते गृहमेधीयो वर्णितः पापनाशनं गृहस्थो येन पदवी मन्दसा न्यासिनां यात् जुह्यं भूलोके बत भूरिभागः लोकं पुनाना मुनयोऽभियन्ति येषां गृहाणा वसतीति साक्षात् गूढं परं ब्रह्म मनुष्यलिङ्गम् स वा अयं ब्रह्म महद्विमृग्यं कैवल्यनिर्वाणसुखानुभूति प्रिय सुहृद्व फलुमातुलेय आत्मार्हणीयो विधिकृद्गुरुश्च न यस्य साक्षात् भवपद्मकादादिभिः रूपं धिया वस्तुतयोपवर्णितं मौनेन भक्त्योपशमेन पूजितः प्रसीदता मे सतः सात्वतां पतिः श्रीशुक उवाच इति देवर्षिणां प्रोक्तं निशम्य भरतर्षभ पूजयामास सुप्रीतः कृष्णं च प्रेमविह्वलः कृष्ण पार्थावपामन्त्र्य पूजितः प्रपदो मुनिः श्रुत्वा कृष्णं परं ब्रह्म पार्थः परमविस्मितः इति दाक्षायणीनां ते पृथग्वंशाः प्रकीर्तिताः देवासुरमनुष्यत्या लोकाजत्र चराचरः इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसहस्र्यां पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुचरिते युधिष्ठिरनारदसंवादे सदाचारनिर्णयो नाम पंचदशोऽध्यायः इति श्रीसप्तमस्कन्धः समाप्तः। हरिः ओं तत्सत्।
हरिः ओं तत्सत् हरिः ओं तत्सत् श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु। भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषः न विद्यते।